ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಗುರು ದತ್ತಾತ್ರೇಯರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಜಪಿಸಿದ್ದೇವೆ ಈ ಮಂತ್ರದಲ್ಲಿ ಹತ್ತು ಬೀಜಾಕ್ಷರಗಳಿವೆ ಮತ್ತು ತುಂಬಾ ಬೇಗ ಈ ಮಂತ್ರವು ಫಲವನ್ನು ಕೊಡುತ್ತದೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ದತ್ತಾತ್ರೇಯ ಮಾಲಾ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿದರೆ ಕಷ್ಟ ಹಾಗೂ ದುಃಖಗಳು ಜೀವನದಲ್ಲಿ ಬರುವ ಮೊದಲೇ ನಾಶವಾಗುತ್ತವೆ ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳ ದುಷ್ಪ್ರಭಾವ ನಾಶವಾಗುತ್ತದೆ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಪಾಪನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನಾಮೃತ ಹೀಗಿದೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಪ್ರವೃತ್ತಿ ಅಂದರೆ ಕರ್ಮ ಮಾಡತಕ್ಕದ್ದು ನಿವೃತ್ತಿ ಅಂದರೆ ಜ್ಞಾನ ಮಾಡಬಾರದ್ದು ಇವುಗಳನ್ನು ಅಸುರರು ಅಂದರೆ ಅಸುರಿ ಭಾವದವರು ಅರಿಯರು ನಿರ್ಮಲತೆ ಅಂದರೆ ಶುಚಿತ್ವ ಸದಾಚಾರ ಸತ್ಯ ಇವುಗಳನ್ನು ಅರಿಯರು ಎಂದು ಭಕ್ತರೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಓಂ ನಮೋ ಭಗವತೆ ದತ್ತಾತ್ರೇಯಾಯ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿ ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ददितात्रेयाय आं ह्रीं क्रों ऐं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ्लौं द्राम् ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं ऐं क्लीं सौः श्रीं लौं द्राम् ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते ददितात्रेयाय आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्राम् ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेया ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेया ॐ आं ह्रीं क्रों ऐं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय आं ह्रीं क्रो मैं क्लीं सौः श्रीं ्लौं द्राम् ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं प्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेया ॐ आं ह्रीं प्रों ऐं क्लीं सौः श्रीं ्लौं द्रां ॐ नमो भगवते दत्तात्रेया ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौ श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेया ॐ ं ह्रीं क्रो ऐं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्राम् ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय ॐ आं ह्रीं क्रो मैं क्लीं सौ श्रीं लौं द्रां ॐ नमो भगवते दत्तात्रेयाय